एषत्येष जनिं मनोऽस्य कठिनं तस्मिन्नटा नीतिः। मद्रक्षायै गिरिसीम्नि कोमलपद न्यासः नो चेद्दिव्यगृहान्तरेषु सुमन स्थल्पेषु वेद्यादिषु। प्रायः सत्सुशिलातलेषु नटनं शम्भो किमर्थं तव। कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चिद्ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः कञ्चिद्दशामीदृशीं यः प्राप्नोति मुधा त्वदर्पितमना जीवन् समुक्तः खलु। बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोनित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ। त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः। पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। जननमृत्युयुतानां सेवया देवतानां न भवति सुखलेश संशयो नास्ति तत्र। अजनिममृतरूपं साम्बमीशं भजन्ते यैह परमसौख्यं ते हि धन्या लभन्ते। शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये। सकलभुवनबन्धो सच्चिदानन्द सिन्धो सदय हृदयगेहे सर्वदा संवसत्वं। जलधिमतनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धप्रवीणः। अशनकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहन्ते कल्पयानीन्दुमौले। पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे। पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभम्। जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभोः। अज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा। अशनगरलं फणिकलापोवसनं चर्म च वाहनं महोक्षः। मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि। यदा कृताम्भोनिधिसेतुबन्धनः करस्थलाधः कृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भव सदाशिवार्चस्तव भावनक्षमः। नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यान समाधिभिर्न तुष्टः। धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि। वचसा चरितं वदामि शम्भो रहमुद्योगविदासु ते प्रसक्तः। मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदाशिवं नमामि।